तथा परं तदनुगुणाय पदार्थाः उच्यन्ते यावन् कल्पयति कल्पपाकृत विकल्प वैकृत अस्मिन् कल्पे ब्रह्म उत्पद्यते यत्र च प्रतिबोध्यते तेषां प्रमाणं स्वरूपं च वक्तव्यमित्यर्थः। कालानुमानं ज्ञानं घटिका परिज्ञानं यथा वक्षति द्वादशार्ध परोन्मानमिति यावन् अतेति यथा योगं सर्वतेवनुपद्यते तेन भूतभवशब्दो यावान् यथेति वाक्यं भवति। कालस्य विशेषं भूतभवशब्द भूतभावं भवायते शब्दः यस्मात् स काल कथम् अनुमीयते इति पूर्वमेव सम्बन्धः। भूतानुपदानां प्रयोगनिमित्तं स्वरूपं प्रोच्यते इति वा आयुष परिमाणं यद्वक्तव्यमिति अग्रेण सम्बन्धः। सतो देवते मनुष्यादीनत्वं सता इति पदं विद्यमानत्वं धर्मः सूचयति। अनेन आविर्भूता कियत् कालं तिष्ठति प्रत्यक्षं अन्यथा वैनाशिक प्रक्रिया अनन्यकालात् सर्वैव कालः सर्वस्य आयुः भवेत्। प्रश्नान्तः कालस्य अनुगतिरिति कालस्य अनुगतिः भवति च अनुकालो महान् कालस्य कथं ज्ञायते इत्यर्थः। रागभाव स्वभावतः कालो न ज्ञायते किन्तु कार्यद्वारा इदानीमिति च कार्यद्वारा सेव कालस्य अनुगति कार्ये गच्छति तदनुवर्तनं तथा स्थूल सूक्ष्माणां कार्याणां नित्यत्वात् अवान्तराणाम् अपि अन्यत कालत्वात् कालस्य अनुगतिर्वा तां कथयन्त्यर्थः। स्वगत्या तां वक्षति ननु कालस्य भेदाय न तु सन्ति इति आशङ्काः या तु लक्ष्यते इति सर्वतः इदानीमिति प्रतीते पदार्थस्तु अनुवृत्ति कालस्य लक्ष्यते अनन्तः आकाशादिव तस्यापि अभिलापो न स्यात् तस्याम् अहिम्रात्यपि क्षमापि गतो महत्त्वकालीन गतिः तथा च कालानुगतिरस्ति परं तत् नियामकं वक्तव्यमिति प्रश्नः। कर्म नानाविधानां गतः प्रवृत्ति प्रकारं नानाविधयोनि सम्पादने सुख दुःख पदानि च यावन्त यादसि इति च परिमाण प्रकारो प्रश्नविषयो बीजसत्तमेति ब्रह्मोदनं महत्त्वा कर्मगत्येति तथा ज्ञानम् आवश्यकत्वं सूचयति। अस्मिन् कर्म समवाय इति च पक्षान्तरं गुणानां सत्त्वादीनां परिमाणं देवतीयां मनुष्यादिरूपाणाम् अभिप्सत्वान् गुणानां कार्याणां गुणसमायरूपाणां वा मध्ये अस्मिन् कर्म समवाय कर्माणां शुल्कलोहित कृष्णानां समवायो मेलनम् इति एकः प्रश्नः। शुल्कं कर्म देवेव शुल्कं पातालवासिनाम् अंतरिक्ष स्वानं वा समवायो मनुष्या इति वक्षति। किञ्च यथा कर्म समवायो किं गुणानां समसो मेलनं पुण्यादेकमाभावेन वा किञ्च येन कर्म समवाय केन कर्माणि योज्यन्ते उत्पद्यन्ते स्वीक्रियन्ते जीवेन भगवता कालादीनं वा गुणगुणिनामपि परिणामम् अभीप्सतामिति कथनार्थं गुणागुणिनां च निर्गुणम् यथा देव अवतार इंद्र अवतार इति भूपातालिनां तदाकाशां च संभव यथा यावान् इति प्रश्नः। अन्नकोशस्य प्राणानां ब्रह्माण्डं कियत् प्रमाणकमिति कोशपदीन् पत्राणां विकासभावान् पत्रस्थाने लोकपरिमाणमपि लोकानो उपर्यदो भावोऽपि निरूपण इति सूचितम्। बाह्यत क्रियतम् आन्तरत क्रियत यथा अनन्त प्रमाणं वक्षति सूर्यादेव अंडगोलकयोर्मध्ये कोट्यासु पंचविंशतिरिति च तथा बाह्यं दशोत्तरीति महत्त्वं सतां तेषामनुचरितं भक्तिः चक्राज्ञानिनं विपरीतं वा वर्णनम् आश्रयमाणं च विनिश्चय आचारत सर्वतस्य अवताराणामनुचरितं तत्रापि यदाश्चर्यतमं काले दमनं गोवर्धनं धर्मादिनि योगानि कानि क्रियन्ति इति
योगमानं संबंध सर्वेदेन नूनां साधारण धर्म सत्यवचनादि सविशेष योगादि सहित सैनिनम् एक शिल्पोपजीविनं राजर्षिणं राजनं भूत्वा ऋषभः यथा मन्वादय तेषां साधारण धर्म विषय धर्म च कथनीय धर्म कृच्छेषु धर्म संकटेषु आपस्थो इति अर्थ जीविनां केवलम् जीववतां धर्मकरणं समावर्तानं को धर्म इति प्रश्नः तत्त्वानां प्रकृतादीनां परिसंख्यानां गुणानां सांख्यमिति यावत् तेषामेव लक्षणं यावत्तको धर्म तेषामेव हेतुपूर्वकं च लक्षणं तथा त्वं तत्र कृत इति पुरुषाराधनविधि भगवत्परिचर्या प्रकार तथा योगस्य विधि योगविशेषाश आध्यात्मिकस्य विधिः योगस्य अष्टांग साधन आध्यात्मिकस्तु समनमननिर्यादास्मिनेव अधिकम् चकारान् राजयोगादीनां लक्षणं कथयति प्रश्न योगेश्वरामपि ऐश्वर्यगति यथा कर्मसु लिङ्गभङ्गस्तु योगिनां लिङ्गशरीरस्य भङ्गः यथा न देहं विभुदेगतं देहं तु तच्चेच्चरमः स्थितमुत्पत्तिं च इति वेदा चत्वार उपवेदा चत्वार आयुर्वेदादेहं धर्माणि धर्मशास्त्राणि इत्यासु भारतानि पुराणं ब्रह्मादि एतेषां लक्षणं परिमाणं च वक्तव्यमिति प्रश्नः संप्लवो नाश यावान् यथेति प्रश्नः सर्वभूतानां महतां भौतिकानां च विक्रमं पराक्रमः कारकरणं भूतानाम् एव प्रतिसंगम कारणे अनुप्रवेष्ट पूर्वक इष्टं यागादि कर्मरूपेण क्रियमाणानाम् अथवा कामानां विषयाणां यो भोग प्रकार सविधि केवलपनात्मापनायुक्तम् एतेषां स्वरूपम् उत्तरत्र वक्ष्यति विधि प्रकार नित्यनिमित्तकादिविधयो वा यश्च अनुशासिनं सर्ग अनुशासिनं जीवविशेष ते भगवत्शरणम् अनुमन्तुं सेरते त्रैलोक्यकर्मानुवर्तिन दैत्याज्ञानेन तदनुवर्तिन कानुसायनम् अन्ये च जीवाः तदनुसायनम् अनुसायनं का यः सर्गः स यावन् यादसिनि प्रश्न पाषण्डस्य वेदमार्गं विरोधिनम् चकारात् आदि धर्मादि संभव उत्पत्ति आदस्यति प्रश्न आत्मदिवस अनुसायी व्यतिरिक्तस्य अन्धमोक्षो ज्ञानिनां मोक्षो दैत्यानां बन्धः उभयोभयेषामिति वा प्रश्न व्यवस्थायां सर्वतः बन्धमोक्षव्यतिरेकेन आत्मा कथं तिष्ठति ईदृशमिति प्रश्न अस्य उत्तरम् अशरीरवा सन्तमिति भविष्यति भगवान् वा अत्र का ब्रह्माण्डे अवतीर्ण स्वतन्त्रोऽपि अत्र आत्ममाया विकिरति अवतीर्य भगवान् कथं कीरति इत्यर्थ अथवा वैकुण्ठे अन्यत्र वा कथां कीरति इति माया सम्बन्धेन कीदृशं भगवच्चरितमित्यर्थ मायां विसृज्य वां यत्र भगवाननुदास्ति साक्षिरूपं सर्वं पश्यन् उदासीनं साङ्ख्यसिद्धान्तगम्यम् तदेकं भगवत्स्वरूपं तन्मूलरूपम् अपि अहोऽसि विना इति प्रश्न उभयकः समर्थत्वात् सन्देह इति विभुरित्यनेन उक्तम् एवम् अत्यन्तोपयोगिनी प्रश्नान् निरूप्य सामान्यत्वान् पृच्छन् उपसंहरति सर्वम् एतदिति एतत्पूर्वोक्तं चकारात् पृष्ठमपि भगवान् पृच्छतु मे मम कार्यार्थम् अनुपूर्वस प्रश्नानुपूर्वेण तथा जिज्ञासा अत्र प्रश्नकृता क्रमेण उत्तरेण तथा चित्तसमाहितं भवति अनुपूर्वमेव वक्तव्यम् इति उक्तम् अस्मद्विकारानुसारेण वा न वक्तव्यं किन्तु तत्त्वतः अनेन मतान्तराण्यपि वेदसामि यद्यपि मम अधिकारो नास्ति श्रवणे तथापि तम् उदाहर्तुम् अर्हसि श्रोतुरपि अधिकारो अपेक्षत इति चेत् तत्र प्रपन्नायै सर्वं वक्तव्यं न च एतदुपचारवचनं
तद्भवानेव जानाति महामुनिति मुनिरन्तःकरणस्थितिं जानाति मां मुनिस्थो भाव्यमपि मम यत्तज्ज्ञानं भाव्यम्